स्वस्तिनेति यजमानस्य कामः पूर्णासन्न मनोरथः पुनस्ति द्वारिकाधीशके यतो यतः समीयसे ततो नो भयं कुरु सन्नाकपयाभ्यो भयन्नः पशुभ्यः पट्टी पेड़ी ने पट्टी में हाथ चढ़ लगा हरि ओम नमो सेवद्रिजाविधियो ब्रह्मचारिणी कतियो ब्रह्मचर्येति पुष्पमेति चतुर्दशं पंचमं स्कन्धनादेति षष्ठं कात्यायनीति च सप्तमं कालरात्रेति महागौरी इतोष्टमं अक्षरास्यश्रेष्ठ कुङ्कुमोक्ता सुसंविदा मया निवेदिता भक्त्या गृहाणां परमेश्वर माल्यादिनी सुगन्धेनि मालदीयादेवे प्रभो मया निदानि पुष्पाणि पूजार्थं प्रतिगृह्यताम् विश्वकर्मणे नमो नमः पूजनं समर्पयामि चोखाक्षतेर बेया જોઈ તમે બે જણા પગે લાગી વિશ્વકર્મા છો વિશ્વકર્મા જે દ્વારકાની રચના કરી કે વિશ્વકર્મા તરીકે તમારી પૂજા કરી છે બરોબર તમે જે દેવ માતાજીને દાદાને જેને માનતા હોય એનું ધ્યાન કરી અને એવા આશીર્વાદ દો કે આ ઘરમાં તમે જ્યાં સુધી તમે ને તમારા સંતાન જે ત્યાં સુખ શાંતિથી રહ્યો જે દેવ આ ચોખા છાટી ગોરબા કેમ ચોખા છાટીને આશીર્વાદ દઈ દો આશીર્વાદ દઈ દો सर्वेभ्यः सर्वधर्मेभ्यो नमस्ते रुद्ररूपेभ्यः मनोच्चाटनादिकं स्वाहा प्रेण संसिद्ध्ये कुंजिका स्मृतमुत्तमा स्वाहा रामे वरीं क्लीं चामुण्डाय विच्चै स्वाहा ॐ ग्लौं ह्रौं क्लीं
पुत्ररूपिण्यै नमस्ते मधुवर्धिनी नमस्ते कैकभारण्ये नमस्ते महिषार्दिने स्वाहा नमस्ते शुम्भहंग्रे च निशुम्भसुरधापिनी जाग्रतं हे महादेवी जपं सिद्धिं कुरुस्व मे स्वाहा ह्रींकारी शुष्यरूपाये ह्रींकारी प्रतिपालिका ह्रींकारी कामरूपिण्यै बीजरूपे नमोऽस्तुते स्वाहा चामुण्डा चण्डघाती च यङ्कारी वरदायिनी चेतावदया नित्यं नमस्ते मन्त्ररूपिणे स्वाहा धाम ह्रीं ध्रूं भुर्जदेवतमे धाम ह्रीं भूं वागदेश्वरी ह्रां क्रीं क्लीं कालिका देवी स्वां क्लीं तुं मे शुभं कुरु स्वाहा होम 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 कालरूपिण्ये जं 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 घनादिनी ह्रां ह्रीं क्लीं भैरवीपत्नी भवान्त्येते नमो नमः स्वाहा ॐ गं जं दं तं पं यं दीं दूं ऐं ह्रीं हां छं धिजाग्रं तृतीय तृतीय दित्तं कुरु कुरु स्वाहा शान्तिं भूं पार्वती पूर्णा खं खिं खुं खेचरी तथा ह्रां क्लीं तुं सप्तसती दैव्या मन्त्रसिद्धिं कुरुस्व मे स्वाहा इदं तु कुञ्जिकस्तोत्र मन्त्रजागर्ति हेतवे भक्तेनैव दातव्यं गोपितं रक्ष पार्वती स्वाहा यस्तु कुञ्जिकया देवी विना सप्ता सती पठेत् तस्य जायते सद्भिर्रण्येरोदनं यथा स्वाहा ह्रीं क्लीं चामुण्डाय विच्चै स्वाहा ॐ ऐं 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 ह्रीं क्लीं अर्बुदादेव्यै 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 आरुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् त्र्यम्बकं यजामहे सुगन्धिं पतिवेदनम् आरुकमिव बन्धनादितो मुक्षीयमामुतः जय महादेवा त्राहि मां शरणागतम् जन्म मृत्यु जरा व्याधि पीडितं कर्मबन्धने ॐ महारुद्राय स्वाहा लोजसवथा भयं क्रीडो हि विश्वतो नः सर्वनामसमनं त्रैलोक्यस्याखिलेश्वरे एवमेव त्वया कार्यमस्मरे विनाशनः शत्रुभञ्जनं शत्रुभञ्जनं स्वाहा अपवित्रं वा सर्वावस्थानतोऽपि वा यस्मरेत् त्रैवाश्वैरक्षिता वीरो भवसीनो यातं वैखाणाम् ॐ वैखाण सर्वलोकं वैखाणाम् महालक्ष्मी विद्महे विष्णुपत्नी धीमहि तन्नो लक्ष्मीः ॐ प्रचोदयात् श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीद ॐ श्रीं ह्रीं श्रीं महालक्ष्म्यै स्वाहा स्वाहा ॐ अग्निवायुसूर्येभ्यः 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 स्वाहा ॐ अग्निवायुसूर्येभ्यः
ओम शिवाय सूर्येभ्यः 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 स्वाहा श्री शत्रुघ्न ओम देव्य स्वरूप